ॐ ह्रीं श्रीं अर्हमर्हद्भ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं सिद्धेभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हम् आचार्येभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हम् उपाध्यायेभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं श्रीगौतमप्रमुख सर्वसाधुभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हम् अर्हद्भ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं सिद्धेभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हम् आचार्येभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हम् उपाध्यायेभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं श्रीगौतमप्रमुख सर्वसाधुभ्यो नमो नमः। एषः पञ्चनमस्कारः सर्वपापक्षयङ्करः मङ्गलानां च सर्वेषां प्रथमं भवति मङ्गलम्। ॐ ह्रीं श्रीं जय विजय अर्हं परमात्मने नमः। एकभक्तोपवासेन त्रिकालं यः पठेदिदं मनोभिलसितं सर्वं फलं च लभते ध्रुवम्। भूषया ब्रह्मचर्येण क्रोधलोभविवर्जितः देवताग्रपवित्रात्मा षण्मासेर्लभते फलम्। अर्हन्तं स्थापयेन्मूर्धनि सिद्धं चक्षुर्ललाटके आचार्यं श्रोत्रयोर्मध्ये उपाध्यायं तु नासिके। साधुवृन्दं मुखस्याग्रे मनः शुद्धिं विधाय च सूर्यचन्द्रनिरोधेन सुधि सर्वार्थसिद्धये। दक्षिणे मदनद्वेषी वामपार्श्वे स्थितो जिनः अङ्गसन्धिषु सर्वज्ञः परमेष्ठी शिवङ्करः। पूर्वासां सृजिनो रक्षेदाग्नेयीं विजितेन्द्रियः दक्षिणासां परं ब्रह्म नैऋतिं च त्रिकालवित्। पश्चिमासां जगन्नाथो वायव्यां परमेश्वरः उत्तरां तीर्थकृत् सर्वाभिसानेऽपि निरञ्जनः। पश्चिमासां जगन्नाथो वायव्यां परमेश्वरः उत्तरां तीर्थकृत् सर्वाभिसानेऽपि निरञ्जनः। पातालं भगवान् अर्हन्नाकाशं पुरुषोत्तमः। पातालं भगवान् अर्हन्नाकाशं पुरुषोत्तमः। रोहिणी प्रमुखा देव्यो रक्षन्तु सकलं कुलम्। पातालं भगवान् अर्हन्नाकाशं पुरुषोत्तमः। रोहिणी प्रमुखा देव्यो रक्षन्तु सकलं कुलम्। ऋषभो मस्तकं रक्षेद् अजितोऽपि विलोचने। ऋषभो मस्तकं रक्षेत् अजितोऽपि विलोचने। सम्भवः कर्णयुगले अभिनन्दनस्तु नासिके। ओष्ठौ श्रीसुमति रक्षेत् दन्तान् पद्मप्रभो विभुः। जिह्वां सुपार्श्वदेवोऽयं तालुं चन्द्रप्रभाभिदः। ओष्ठौ श्रीसुमति रक्षेत् दन्तान् पद्मप्रभो विभुः। जिह्वां सुपार्श्वदेवोऽयं तालुं चन्द्रप्रभाभिदः। कण्ठं श्रीसुविधि रक्षेत् हृदयं जिनशीतलः। श्रेयांसो बाहुयुगलं वासुपूज्यः करद्वयम्। कण्ठं श्रीसुविधि रक्षेत् हृदयं जिनशीतलः। श्रेयांसो बाहुयुगलं वासुपूज्यः करद्वयम्। अङ्गुलीर्विमलो रक्षेत् अनन्तोऽसौ नखानपि। अङ्गुलीर्विमलो रक्षेत् अनन्तोऽसौ नखानपि। श्रीधर्मोऽप्युदरास्थिनीं श्रीशान्तिर्नाभिमण्डलम्। अङ्गुलीर्विमलो रक्षेत् अनन्तोऽसौ नखानपि। श्रीधर्मोऽप्युदरास्थिनी श्रीशान्तिर्नाभिमण्डलम्।
कंठं श्रीसुविधिरक्षेत् हृदयं चिनशीतलः श्रेयांसो बाहुयुगलं वासुपूज्यः करद्वयम् कंठं श्रीसुविधिरक्षेत् हृदयं चिनशीतलः श्रेयांसो बाहुयुगलं वासुपूज्यः करद्वयम् कंठं श्रीसुविधिरक्षेत् हृदयं जिनशीतलः श्रेयांसो बाहुयुगलं वासुपूज्यः करद्वयम् कंठं श्रीसुविधिरक्षेत् हृदयं जिनशीतलः श्रेयांसो बाहुयुगलं वासुपूज्यः करद्वयम् अङ्गुलिर्विमलो रक्षेत् अनन्तो सौनखानपि श्रीधर्मोऽप्युदरास्तेनि श्रीशान्तिर्नाभिमण्डलम् अङ्गुलिर्विमलो रक्षेत् अनन्तो सौनखानपि श्रीधर्मोऽप्युदरास्थिनि श्रीशान्तिर्नाभिमण्डलम् अङ्गुलिर्विमलो रक्षेत् अनन्तो सौनखानपि श्रीधर्मोऽप्युदरास्थिनि श्रीशान्तिर्नाभिमण्डलम् श्रीकुन्थुर्गृह्यकं रक्षेदरो लोमकटितटम् श्रीकुन्थुर्गृह्यकं रक्षेदरो लोमकटितटम् श्रीकुन्थुर्गृह्यकं रक्षेदरो लोमकटितटम् मल्लिरूरुपृष्ठमंसं जङ्गे च मुनिसुव्रतः श्रीकुन्थुर्गृह्यकं रक्षेदरो लोमकटितटम् मल्लिरूरुपृष्ठमंसं जङ्गे च मुनिसुव्रतः श्रीकुन्थुर्गृह्यकं रक्षेदरो लोमकटितटम् मल्लिरूरुपृष्ठमंसं जङ्गे च मुनिसुव्रतः पादाङ्गुलिर्नमि रक्षेत् श्रीनेमिश्चरणद्वयम् श्रीपार्श्वनाथः सर्वाङ्गं वर्धमानश्चिदात्मकम् पादाङ्गुलिर्नमि रक्षेत् श्रीनेमिश्चरणद्वयम् पादाङ्गुलिर्नमि रक्षेत् श्रीनेमिश्चरणद्वयम् पादाङ्गुलिर्नमि रक्षेत् श्रीनेमिश्चरणद्वयम् श्रीपार्श्वनाथः सर्वाङ्गं वर्धमानश्चिदात्मकम् पादाङ्गुलिर्नमि रक्षेत् श्रीनेमिश्चरणद्वयम् श्रीपार्श्वनाथः सर्वाङ्गं वर्धमानश्चिदात्मकम् पृथ्वी जल तेजस्क वायवाकाशमयं जगत् रक्षेदशेषपापेभ्यो वितरागो निरञ्जनः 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 राजद्वारे श्मशाने च सङ्ग्रामे शत्रुसङ्कटे व्याघ्रजौराग्निसर्पादिभूतप्रेतभयाश्रिते राजद्वारे श्मशाने च सङ्ग्रामे शत्रुसङ्कटे व्याघ्रचौराग्निसर्पादिभूतप्रेतभयाश्रिते अकाले मरणे प्राप्ते दारिद्रापत्समाश्रिते अपुत्रत्वे महादुःखे मूर्खत्वे रोगपीडिते अकाले मरणे प्राप्ते दारिद्रापत्समाश्रिते अपुत्रत्वे महादुःखे मूर्खत्वे रोगपीडिते अकाले मरणे प्राप्ते दारिद्रापत्समाश्रिते अपुत्रत्वे महादुःखे मूर्खत्वे रोगपीडिते अकाले मरणे प्राप्ते दारिद्रापत्समाश्रिते
अपुत्रत्वे महादुःखे मूर्खत्वे रोगपीडिते अकाले मरणे प्राप्ते दारिद्र्यापत्समाश्रिते अपुत्रत्वे महादुःखे मूर्खत्वे रोगपीडिते डाकिनी शाकिनी ग्रस्ते महाग्रह गणार्दिते नद्युत्तारे द्वैषम्ये व्यसने चापदी स्मरेत् डाकिनी शाकिनी ग्रस्ते महाग्रह गणार्दिते नद्युत्तारे द्वैषम्ये व्यसने चापदी स्मरेत् डाकिनी शाकिनी ग्रस्ते महाग्रह गणार्दिते नद्युत्तारे द्वैषम्ये व्यसने चापदी स्मरेत् प्रातरेव समुत्थाय यः स्मरे जिनपञ्जरं तस्य किञ्चित् भयं नास्ति लभते सुखसम्पदः प्रातरेव समुत्थाय यः स्मरे जिनपञ्जरं तस्य किञ्चित् भयं नास्ति लभते सुखसम्पदः प्रातरेव समुत्थाय यः स्मरे जिनपञ्जरं तस्य किञ्चित् भयं नास्ति लभते सुखसम्पदः जिनपञ्जरनामेदं यः स्मरेदनुवासरं जिनपञ्जरनामेदं यः स्मरेदनुवासरम्